ॐ तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यं हुतामृतत्वस्येशानः यदन्नेनाधिरोहति एतावानस्य महिमा अथोज्जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्ववदेत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वन्व्यक्रामतु शासनानशने अभि तस्माद् जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो परः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्मयुध्मशरद्धविः ओं विष्णोर्नुकं वीर्याणि प्रवोचं यः पार्थिवानिव ममेरजागुंसयो अस्कभायदुत्तरगुं सधस्थं विचक्रमाणस्त्रेधोरुगायो विष्णो रराटमसि विष्णोः पृष्ठमसि विष्णोस्न्यप्त्रेस्थो विष्णोस्यूरसि विष्णोः ध्रुवमसि वैष्णवमसि विष्णवे त्वा श्रेयोवसीयायत्सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागुस्तेजस्वानाथभग्गुस्तपन्नभितपन्नु रोचनो रोचमानः शोभनः शोभमानः कल्याणः ॐ यवं वस्त्राणि बीवसावसाधेयोरच्छिद्रामन्तवो हसर्गाः अवातिरतमनुतानि विश्वर्तेन मित्रावरुणा सचेते सुमङ्गलीर्यं वधूरिमागम समेत पश्यदा सौभाग्यमस्येदत्वायाधास्तं विपरेतनः ओं हिरण्यपात्रं मधोः पूर्णं दधाति मधव्यो सानीति एकधा ब्रह्मण उपहरति एकदैव यजमानायुस्तेजो दधाति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं वारमहेष्ट्यगुं राज्यं महाराज्यमाधिपत्न्यं सम्राजं च विराजं च अभिश्रीर्याचनो गृहे लक्ष्मीराष्ट्रस्यामुखेतया मासकुं सृजामसि वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलं सन्ततश्रीरस्तु सन्मङ्गलानि भवन्तु। हर नमः पार्वतीपतये हर हर महादेव गोविंद गोविंद।